प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायूकामार्धसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं तीक्ष्णपिङ्गाक्ष गजवक्त्रं चतुर्दगं लम्बोदरं पञ्चमं च षष्ठविकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकं नवमं पालचन्द्रां च दशमं तु विनायकम् एकादशं गणपतिं द्वादश तु गणनाय गजाननं द्वादशैतानि नामानि त्रिसन्धये पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रादि लभते पुत्रां मोक्षान् लभते गतिं जपत् गणपतिस्तोत्रं षड्भिर्नास्ये फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् स्वं गणेशस्य प्रसादतः। ॐ संकष्टहर संकटनाशन गणेशस्तोत्रं स्वानम समर्पयामि।